शम्भो देवाडः मध्ये कुमारं श्री महागणपते नमः। श्री अरसवेन्द्र महागणपते राहुकेतु मूर्त्याधराज नमः। श्री महागणपते नमः। ॐ ह्रीं क्रीं अस्त्रे नमः। प्राणप्रदत्त महामन्त्रस्य ब्रह्मा विष्णु महेश्वरः हृदयारुद्रजामदत्वानि शान्तावासिये सकल जगत्रेण संकारहारिणि प्राणशक्तिः परादेवता आदेश हे मध्यमाध्याय नमः, हृदयाय नमः, शिरसे स्वाहा, शिखाय वसुडो, ओम अस्त्राय पटो, नेत्रोभ्य नमः, हृदयमूर्ते नमः। श्री महागणपति अरसदेव महागणपति राहु केतु नमः। शिवः मम जीवः कुम्भपिम्बादिकं नमः। कुम्भप्रवेशे प्रवेश्य पुनरागच्छ गच्छ। ओम ह्रीं पुरं पुरं सं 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 यं यं यरलवंशः अंश स्वाहा। श्री महागणपति अरसदेव गणपति श्री राहु केतु मूर्ति जीवः मम जीवः कुम्भपिम्बादिकं कुम्भं प्रवेश्य प्रवेश्य पुनरागच्छ गच्छ। ओम क्रीं पुरं पुरं मर्मरूपं जीवरूपं ओम क्रीं पुरं यरलवंशः अंश स्वाहा। श्री अरसदेव महागणपति राहु केतु जीवः मम जीवः वाक्चक्राय नमः। जन्मगे जन्मगे दुःखादिकं दुःखादिकं कुम्भं प्रवेश्य प्रवेश्य पुनः गच्छ गच्छ। ओम क्रीं पुरं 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 सं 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 यं यं अय्या श्री महागणपति राहु केतु श्री जीवः मम जीवः नक्षत्राणि नमः। जन्मगे जन्मगे तत् तुम्भय तुम्भय दुःखादिकं दुःखादिकं कुम्भं प्रवेश्य प्रवेश्य पुनः गच्छ गच्छ। ओम क्रीं सं सं यं यं यरलवंशः अंश स्वाहा। श्री महा अरसदेव महागणपति राहु केतु जीवः मम जीवः मर्मरूपं जीवरूपं स्थापया स्थापया बिम्बादिकं प्रवेश्य प्रवेश्य पुनरागच्छ गच्छ। ओम क्रीं क्रों क्रीं सं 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 यं यं अय्यां यरलवंशः।